नपदेन्नस्य नो देशनमेव स्य सुखमीनाः प्रप्रदातारन्दारिग ऊर्जन्नो देहि द्विपदे चतुःपदे चतुरस्त्रमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् प्रोक्षयेत्। सत्यन्तवर्तेन परिखिञ्चामि धेनमुद्राम् अमृतीकृत्य ग्रासमुद्रया नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ।